वसते लक्ष्मी करमध्ये सरस्वती करमूलेतु गौरी स्यात् प्रभाते करदर्शनम् समुद्रवसने पर्वत स्तवमण्डिते विष्णुपत्नि नमस्तुभ्यं पादस्पर्शं क्षमस्व मे अहल्या द्रौपदी सीता ఒకసారి చెప్పండి అహల్యా ద్రౌపది सीता तारा मंडोदरी तथा पंचकन्या स्मरेन् नित्यं महापातक नाशनम् पुण्यश्लोको नलो राजा पुण्यश्लोको युधिष्ठिरः पुण्यश्लोका च वैदेही पुण्यश्लोको जनार्दनः कार्कोटकस्य नागस्य दमयन्त्याः नलस्य च ऋतुपर्णस्य राजर्षेः कीर्तनं कलिनाशनम् अश्वत्थामा बलिर्व्यासः हनुमांश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः